श्रीनरसिंहस्तुतिः। प्रह्लाद उवाच। ब्रह्मादयः सुरगणा मुनयोऽथ सिद्धाः सत्त्वैकतानमतयो वचसां प्रवाहैः नाराधितुं पुरगणैरधुनापि पिप्रुः किं तोष्टुमर्हति स मे हरिरुग्रजातेः। मन्ये धनाभिजनरूपतपः श्रुतौजः तेजः प्रभावबलपौरुषबुद्धियोगाः नाराधनाय हि भवन्ति परस्य पुंसो भक्त्या तुतोष भगवान् गजयूथपाय। विप्राद्विषड्गुणयुतादरविन्दनाभ पादारविन्दविमुखाच्छ्वपचं वरिष्ठम् मन्ये तदर्पितमनो वचने हितार्थ प्राणं पुनाति सकुलं न तु भूरिमानः। नैवात्मनः प्रभुरयं निजलाभपूर्णो मानं जनाद विदुषः करुणो वृणीते यद्यज्जनो भगवते विदधीतमानम् तच्चात्मने प्रतिमुखस्य यथा मुखश्रीः। तस्मादहं विगतविक्लव ईश्वरस्य सर्वात्मना महि गृह्णामि यथा मनीषम् नीचो जया गुणविसर्गमनुप्रविष्टः पूयेत येन हि पुमाननुवर्णितेन सर्वे ह्यमी विधिकरास्तव सत्त्वधाम्नो ब्रह्मादयो वयमिवेश न चोद्विजन्तः क्षेमाय भूतय उतात्मसुखाय चास्य विक्रीडितं भगवतो रुचिरावतारैः तद्यच्छ मन्युमसुरश्च हतस्त्वयाद्य मोदेत साधुरपि वृश्चिकसर्पहत्या लोकाश्च निर्वृतिमिताः प्रतीयन्ति सर्वे रूपं नृसिंहविभयाय जनाः स्मरन्ति नाहं बिभेम्यजितते अतिभयानकस्य जिह्वार्कनेत्रभ्रकुटीरभसोऽग्रदंष्ट्रात् आन्त्रसृजः क्षतजकेसरशङ्कुकर्णान् निह्रादभीतदिगिभादरिभिन्नखाग्रात् त्रस्तोऽस्म्यहं कृपणवत्सल दुःसहोग्र संसारचक्रकदनाद्ग्रसतां प्रणीतः बद्धः स्वकर्मभिरुषत्तं तेङ्घ्रिमूलम् प्रीतोपवर्गशरणं ह्वयसे कदानु यस्मात् प्रिया प्रियवियोगसयोगजन्म शोकाग्निना सकलयोनिषु दह्यमानः दुःखौषधं तदपि दुःखमतद्धियाहम् भूमन् भ्रमामि वद मे तव दास्ययोगम् सोऽहं प्रियस्य सुहृदः परदेवताया लीलाकथास्तव नृसिंहविरिञ्च गीताः अञ्जस्थितर्म्यनुगृणन् गुणविप्रमुक्तो दुर्गाणि ते पदयुगालय हंससङ्गः बालस्य नेह शरणं पितरौ नृसिंह नार्तस्य चागदमुदन्वति मज्जतो नहुः तप्तस्य तत्प्रतिविधिर्यैहाञ्जसेष्टः तावद्विभो तनुभृतां त्वदुपेक्षितानां यस्मिन्यतो यर्हि येन च यस्य यस्मात् यस्मै यथा यदुत यस्त्वपरः परो वा भावः करोति विकरोति पृथक् स्वभावः सञ्चोदितस्तदखिलं भवतः स्वरूपम् माया मनः सृजति कर्ममयं बलीयः कालेन चोदितगुणानुमतेन पुंसः
छन्दोमयं यदुजयार्पितषोडशारम् संसारचक्रमजकोऽतितरे त्वदन्यः स त्वं हि नित्यविजितात्मगुणः स्वधाम्ना कालो वशीकृतविसृज्य विसर्गशक्तिः चक्रे विसृष्टमजयेश्वर षोडशारे निष्पीड्यमानमुपकर्ष विभो प्रपन्नम् दृष्टा मया दिवि विभोऽखिलधिष्ण्यपानाम् आयुः श्रियो विभव इच्छति याञ्जनोऽयम् येऽस्मत्पितुः कुपितहास विजृम्भितभ्रू विस्फूर्जितेन लुलितः स तु ते निरस्तः तस्मादमुस्तनुभृतामहमाशिषोऽज्ञ आयुः श्रियं विभवमैन्द्रियमाविरिञ्चात् नेच्छामि ते विलुलितानुर्विक्रमेण कालात्मनोपनय मां निजभृत्य पार्श्वम् कुत्राशिषः श्रुतिसुखा मृगतृष्णिरूपाः क्वेदं कलेवरमशेषरुजां विरोहः निर्विद्यते न तु जनो यदपीति विद्वान् कामानलं मधुलवहि शमयन् दुरापैः क्वाहं रजः प्रभव ईश तमोऽधिकेऽस्मिन् जातः सुरेतरकुले क्व तवानुकम्पा न ब्रह्मणो न तु भवस्य न वैरमाया यन्मेऽर्पितः शिरसि पद्मकरः प्रसादः नैषा परावरमतिर्भवतो ननु स्यात् जन्तोर्यथात्मसुहृदो जगतस्तथापि संसेवया सुरतरोरिव ते प्रसादः सेवानुरूपमुदयो न परावरत्वम् एवं जनं निपतितं प्रभवाहि कूपे कामाभिकाममनूयः प्रपतन् प्रसङ्गात् कृत्वात्मसात् सुरर्षिणा भगवन् गृहीतः सोऽयं कथं नु विसृजे तव भृत्य सेवाम् मत्प्राणरक्षणमनन्तपितुर्वधश्च मन्ये स्वभृत्य ऋषिवाक्यामृतं विधातुम् खड्गं प्रगृह्य यद्वोचद सद्विधित्सुः त्वामीश्वरो मदपरोऽवतु कं हरामि एकस्त्वमेव जगते तदमुष्य यत्त्वम् आद्यन्तयो पृथग्वस्यसि मध्यतश्च सृष्ट्वा गुणव्यतिकरं निजमाययेदम् नानेव तैर्वसितस्तदनुप्रविष्टः त्वं वा इदं सदसदीश भवांस्ततोऽन्यो माया यदात्मपरबुद्धिरियं ह्यपार्था यद्यस्य जन्मनिधनं स्थितिरीक्षणं च तद्वै तदेव वसुकालवदश्नितर्वोः न्यस्येदमात्मनि जगद्विलयाम्बुमध्ये शेषे आत्मना निजसुखानुभवो निरीहः योगेन मीलितदृगात्मनिपीतनिद्रः तुर्ये स्थतो न तु तमो न गुणांश्च युङ्क्षे तस्यैव ते वपुरिदं निजकालशक्त्या सञ्चोदितप्रकृतिधर्मणे आत्मगूढम् अम्भस्यनन्तशयनाद्विरमत्समाधेर्नाभेरभूत स्वकणिकावटवन्महाब्जम् तत्सम्भवः कविरतोऽन्यदपश्यमानः त्वां बीजमात्मनि ततं स्वबहिर्विचिन्त्य नाविन्ददब्धशतमप्सु निमज्जमानो जातेऽङ्कुरे कथमुहोपलभेत बीजम् स त्वात्मयोनिरतिविस्मत आस्थितोऽब्जम् कालेन तीव्रतपसा परिशुद्धभावः
त्वामात्मनीश भुवि गन्धमिवातिसूक्ष्मम् भूतेन्द्रियाशयमये विततं ददर्श। एवं सहस्रवदनाङ्घ्रिशिरः करोरु नासास्य कर्णनयनाभरणायुधाढ्यम् मायामयं सदुपलक्षितसन्नवेशम् दृष्ट्वा महापुरुषमापमुदं विरिञ्चः। तस्मै भवान् हयशिरस्तनुवं च बिभ्रत् वेदद्रुहावति बलौ मधुकैटभाख्यौ हत्वा नयच्छ्रुतिगणास्तु रजस्तमश्च सत्वं तव प्रियतमां तनुमामनन्ति इत्थं नृतिर्यगऋषिदेवझषावतारैर्लोकान् विभावयसि हंसि जगत्प्रतीपान् धर्मं महापुरुषपासि युगानुवृत्तम् छन्नः कलौ यद्भवस्त्रियुगोऽथ सत्वम् नैतन्मनस्तव कथासु विकुण्ठनाथ सम्प्रीयते दुरितदुष्टमसाधु तीव्रम् कामातुरं हर्षशोकभयैषणार्तम् तस्मिन् कथं तव गतिं विमृशामि दीनः। जिह्वैकतोऽच्युत विकर्षति मा वितृप्ता शिष्णोऽन्यतस्त्वगुदरं श्रवणं कुतश्चित् घ्राणोऽन्यतश्च फलदृक् क्व च कर्मशक्तिर्बह्व्यः सपत्न्यैव गेहपतिं लुनन्ति एवं स्वकर्म पतितं भव वैतरण्याम् अन्योन्यजन्म मरणाशन भीतम् पश्यन् जनं स्वपरविग्रह वैरमैत्रम् हन्तेति पारचरपिप्रिहि मूढमद्य को न्वत्र तेऽखिल गुरो भगवन् प्रयास उत्तारणेस्य भवसम्भवलोपहेतोः मूढेषु वै महदनुग्रहार्तबन्धो किं तेन ते प्रियजनाननुसेवतां नः नैवोद्विजे परदुरत्यय वैतरण्यः त्वद्वीर्यगायन महामृतमग्नचित्तः शोचे ततो विमुखचेतस इन्द्रियार्थ माया सुखाय भरमुद्वहतो विमूढान् प्रायेण देवमुनयः स्वविमुक्तिकामा मौनं चरन्ति विजनेन परार्थनिष्ठाः नैतान् विहाय कृपणान् विमुमुक्ष एको नान्यं त्वदस्य शरणं भ्रमतोऽनुपश्ये यन्मैथुनादिगृहमेधि सुखं हि तुच्छम् कण्डूयनेन करयोरिव दुःखम् तृप्यन्ति नेह कृपणा बहु दुःखभाजः कण्डूतिवन्मनसि जम्बिषहेत धीरः मौनव्रत श्रुत तपो अध्ययन स्वधर्म व्याख्यारहो जप समाधय आपवर्ग्यः प्रायः परं पुरुष ते त्वजितेन्द्रियाणाम् वार्ता भवन्त्युत नवात्र तु दाम्भिकानाम् रूपे इमे सदसति तव वेद सृष्टे बीजाङ्कुराविव न चान्यदरूपकस्य युक्तः समक्षमुभयत्र विचिन्वते त्वाम् योगेन वह्निमिव दारुषु नान्यतः स्यात् त्वं वायुरग्निरवनिर्वियदम्बुमात्रः प्राणेन्द्रियाणि हृदयं चिदनुग्रहश्च सर्वं त्वमेव सगुणो विगुणश्च भूमन् नान्यत्वदस्त्यपि मनो वचसा निरुक्तम् नैते गुणा न गुणिनो महदादयो ये सर्वे मनः प्रभृतयः सह देवमर्त्याः
आद्यन्तवन्तोर्गाय विदन्ति हि त्वाम् एवं विमृश्य सुधियो विरमन्ति शब्दात् तत्यहत्तम नमः स्तुतिकर्म पूजः कर्म स्मृतिश्चरणयोः श्रवणं कथायाम् संसेवया त्वयि विनेति षडङ्गया किम् भक्तिं जनः परमहंसगतौ लभेत भक्तिं जनः परमहंसगतौ लभेत इति प्रहलाद कृता श्री नरसिंह स्तुति समाप्ता। बोलो नरसिंह भगवान की जय।